ङितां लकाराणाम् अर्थप्रतिपादनम् आरभते भूषणसारकारः। भूषणसारः लङादिक्रमेण ङिताम् अर्थमाह। तत्र कारिका ह्योभूते प्रेरणादौ च भूतमात्रे लङादेः सत्यां क्रियाधिपतौ च भूते भाविनि लृङ् स्मृतः। लङर्थमाह ह्योभूत इति अनद्यतनभूत इत्यर्थः। अनद्यतने लङ् इति सूत्रात् यथा अस्य पुत्रो अभवत् इत्यादि। लङः विधानं ह्योभूते इत्युच्यते। ह्यः इत्युक्ते अस्य दिनस्य पूर्वदिनमिति नार्थः। अस्मात् दिनात् पूर्वकालः पुरातनं वा भवतु इदानीन्तनं वा भवतु यद्यत् सम्भूतं तद् अनद्यतनभूते सम्भूतम् इति कृत्वा अनद्यतने भूते इत्यर्थे ह्योभूते इति प्रयोगः। निरुक्ते ह्यः हीनः कालः। हीनः इत्यस्य गतः काल इत्यर्थः। अत्र ह्यः इत्यनेन यस्मिन् दिने उच्यते वक्त्रा ततः पूर्वस्मिन् दिने वा ततः पूर्वं वा यद्यत् सञ्जातं तत्सर्वम् अनद्यतनम् इति वदामः। एवञ्च अनद्यतने भूते इत्यर्थः। सूत्रमस्ति पाणिनेः अनद्यतने लङ्। अस्य पुत्रोऽभवत्, अस्य पुत्रः अभवत् इति लङ् लकारेण कथनम्। एवञ्च यस्य पुत्रः जातः तस्य विषये उच्यते अस्य पुत्रः अभवत्। अभवत् इत्युक्ते एतादृश कथनदिने नास्ति, ततः पूर्वं यस्मिन् कस्मिंश्चित् दिने पुत्रः जातः। एवं तर्हि पुत्रो अभवत् इति वाक्यम्। एवं ह्योभूते अनद्यतने भूते एव लङ्। अनद्यतने परोक्षे भूते लिट् इति पूर्वमेव उक्तं। पुनः अद्यतने भूते वा अनिदने भूते वा सामान्येन कस्य लकारस्य प्रयोगः इति पश्चात् आगमिष्यति। लुङ् लकारः तत्र अस्ति। क्रमेण अत्र उच्यते कारणेन लङः प्रतिपादनानन्तरं लिङः अर्थं वदति। भूषणसारः लिङर्थमाह प्रेरणादौ इति विधिनिमन्त्रण आमन्त्रणाधीष्ट सम्प्रश्नप्रार्थनेषु लिङ् इति सूत्रात्। तत्र विधिः प्रेरणं भृत्यादेर्निकृष्टस्य प्रवर्तनं, निमन्त्रणं नियोगकरणम् आवश्यके प्रेरणेत्यर्थः। आमन्त्रणं कामचारानुज्ञा, अधीष्टं सत्कारपूर्वको व्यापारः। एतच्चतुष्टयानुगतप्रवर्तनात्वेन वाच्यता लाघवात्। लिङर्थं वदति प्रेरणादौ। कारिकायां प्रेरणादौ इत्यस्ति। ह्योभूते लङ् प्रेरणादौ लिङ् इति क्रमेण अस्माभिः उच्यते। क्रमेण व्यवहारः। तत्र सूत्रं किं? विधिनिमन्त्रण आमन्त्रण अधीष्ट सम्प्रश्न प्रार्थनेषु लिङ्। विधिः अस्ति, निमन्त्रणमस्ति, आमन्त्रणमस्ति, अधीष्टमस्ति, सम्प्रश्नः अस्ति, प्रार्थनमस्ति। एतेषु अर्थेषु लिङ् लकारस्य प्रयोगः। तत्र सम्प्रश्नः प्रश्नाः सन्ति तर्हि विषयज्ञानाय एकः प्रश्नः क्रियते तर्हि सः सम्प्रश्नः भवति। सम्प्रश्नविषये अत्र प्रेरणा इति न उच्यते। अतः सम्प्रश्नं त्यक्त्वा
अन्येषां विषये उच्यते, अन्येषां विवरणं दीयते यत्र तत्र विधिः प्रेरणं। प्रेरणं नाम सर्वत्रापि प्रेरणमेव अस्ति। अत्र विधौ प्रेरणा अस्ति, निमन्त्रणे प्रेरणा अस्ति, आमन्त्रणे प्रेरणा अस्ति, अधीष्टे प्रेरणा अस्ति, प्रार्थनेऽपि प्रेरणा अस्ति। प्रेरणा नाम अन्यस्य कर्मणि नियोगः। येन उच्यते अन्यं प्रति, तेन स्वस्य अभीष्टे कर्मणि अन्यस्य नियोगः प्रेरणा भवति। तत्र लिङ्लकारस्य धातुः यः, तस्य धातोः यदर्थः व्यापारः, तादृशव्यापारे अपरस्य नियोगः अस्ति। एवञ्च तादृशनियोगः तादृशकर्मणि प्रवर्तन एव अत्र प्रेरणं। तत्र विधिः कीदृशं प्रेरणं भवति? भृत्यादेः निकृष्टस्य प्रवर्तनं। निकृष्टस्य नाम स्थानाद्य रीत्या स्वस्य अधस्तात् यः अस्ति सः निकृष्टः। एवं स्वामी अस्ति, भृत्यः अस्ति, एवञ्च स्वामी अपेक्षया निकृष्टः भवति भृत्यः, स्वामी तत्र उत्कृष्टः। एवञ्च तत्र तादृशरीत्या यः अधस्तात् भवति तं यस्मिन् कस्मिंश्चित् कर्मणि प्रेरयेत् तर्हि लिङ्लकारेण कर्तुं शक्यते। तत्र यदि स्वामी वदति पचेः ओदनं, तत्र प्रवर्त्येन पाचकः स्यात् तत्र अथवा सेवकः स्यात्, तं प्रति स्वामी वदति ओदनं पचेः। तत्र स्वामिनः वचनम् उल्लङ्घयितुं न शक्नोति पाचकः प्रवर्त्यः। एवञ्च पाचकं प्रति यद्वाक्यं लिङ्लकारेण स्वामी वदति तदेव तत्र प्रेरणा अस्ति। तत्र लिङ्गन्तेन प्रेरणा उच्यते, तत्र प्रेरणा लिङ्गर्थः अस्ति। एवं पचेः इत्यत्र लिङ्गकारस्य प्रेरणार्थः। एवञ्च स्वामिना पाके नियुक्तः अस्ति सेवकः, तेन सेवकेन अवश्यं पाकः करणीयः। अत एव उच्यते भृत्यादेः निकृष्टस्य प्रवर्तनं विधिः। तादृशप्रेरणमेव विधिः। निमन्त्रणं किं? निमन्त्रणेपि प्रेरणांशः अस्ति, प्रेरणा अस्ति। निमन्त्रणं नियोगकरणम् आवश्यके प्रेरणेत्यर्थः। आवश्यके श्राद्धकर्मादौ प्रेरणमेव निमन्त्रणं। तद्यथा तत्र नित्यकर्माणि सन्ति, नैमित्तिककर्माणि सन्ति। तानि कर्माणि अवश्यं कर्तव्यानि। तत्र उदाहरणमस्ति श्राद्धं कर्म। पित्रादीनां श्राद्धं करणीयं। तस्मिन् अवसरे श्राद्धे भोजनम् अपि करणीयमस्ति। तत्र भोजनार्थं कदाचित् ब्राह्मणाः आहूयन्ते। एवञ्च ब्राह्मणान् प्रति अत्र श्राद्धे भोजनं करणीयमिति उच्यते। परन्तु यस्मिन् अवसरे अपरः कश्चन ब्राह्मणः श्राद्धभोजनार्थं न
उपस्थितः अस्ति न लभ्यते तर्हि तत्र किं कर्तुं शक्यते? एवञ्च मातामहः तत्र दुहितुः पुत्रं प्रेरयति। अत्र आगत्य भुञ्जीथाः इति। तत्र यदि ब्राह्मणेन सिद्धं भुज्यताम् इत्युक्ते प्रत्याख्यायते तर्हि प्रत्याख्यातुः अधर्मः भवति। अतः अवश्यं कर्तव्यं। नित्यं नैमित्तिकञ्च यदवश्यं कर्तव्यमस्ति तत्र निमन्त्रणमेव वस्तुतः अत्र निमन्त्रणम् इत्युच्यते। एवञ्च दौहित्रः आगत्य भोजनं करोत्येव। एवञ्च दौहित्रं प्रति श्राद्धभोजनार्थं नियोगः इह भुञ्जीथाः इति तादृशकथनमेव निमन्त्रणस्य उदाहरणम्। आवश्यके कर्मणि अवश्यं कर्तव्ये, आवश्यकं नाम अवश्यं कार्यमस्ति, आवश्यके अवश्यं कर्तव्ये कर्मणि प्रेरणा एव। एवञ्च प्रेरणा प्रवर्तकेन, उदाहरणं मातामहादिना प्रवर्तस्य दौहित्रादेः भवति। पुनः अत्र आमन्त्रणम् अस्ति। आमन्त्रणस्य अर्थः उच्यते कामचारानुज्ञा, कामेन इच्छया करणं। यस्य इच्छा अस्ति तस्य आमन्त्रणं भवति, परन्तु तस्य प्रवर्त्यस्य कामचारः अस्ति तर्हि तादृशकामचारं कर्तुम् अनुज्ञा भवति आमन्त्रणम्। सः कदाचित् कुर्यात्, कदाचित् न कुर्यात्। यदि कञ्चित् आहूय तत्र भवान् मम गृहम् आगच्छेत्, मम गृहे एवञ्च शक्तिः अस्ति, भोजनादिकमस्ति, भवताम् इच्छानुसारेण भवान् शक्नोति तर्हि आगच्छतु, भवतः इच्छा अस्ति तर्हि आगच्छतु। तर्हि तत्र भवान् भुञ्जीत, त्वं भुञ्जीताः मम गृहे अद्य सायम् इत्यादि यदि कथ्यते तर्हि तत्र कामचारानुज्ञा अस्ति। भवतः इच्छा अस्ति तर्हि, भवतः तदर्थम् अवसरः अस्ति तर्हि, सौकर्यमस्ति तर्हि भवान् आगत्य मम गृहे भोजनं कुर्यात् इत्यर्थः। त्वं भुञ्जीथाः मम गृहे अद्य सायम् इत्यादि कथनं तत्र आमन्त्रणं भवति। एवं विवाहादिषु तत्रापि भोजनादिषु केषाञ्चित् आमन्त्रणं भवति। एवञ्च यः आमन्त्र्यते तस्य तत्र गन्तुम् इच्छा अस्ति तर्हि सः गच्छति, तत्र प्रविश्य भोजनादिकं करोति। एवमेव तत्र कामचारानुज्ञा एव आमन्त्रणम्। पुनः अशीष्टमस्ति। अशीष्टं नाम सत्कारपूर्वको व्यापारः। इदानीं पुत्रस्य केनापि अध्यापनं करणीयं, पुत्रमध्यापयेत्, भवान् मम पुत्रम् अध्यापयेति आचार्यं वाध्यायं कञ्चन सत्कृत्य वदति। तस्य यथोचितं सत्कारं कृत्वा वदति तर्हि तदधीष्टं भवति।
तत्र शास्त्रविध्यनुसारेण वा अथवा शिष्टाचार अनुसारेण वा आचार्यस्य यः पाठयितुं योग्यः अस्ति तस्य सत्कारं कृत्वा तं प्रति वदति, भवान् मम पुत्र अध्यापयेत् अथवा त्वं मम पुत्रम् अध्यापयेः इति तद् अधीष्टं भवति। तत्र निर्बन्धः नास्ति, करणीयमिति निर्बन्धः नास्ति तत्रापि, परन्तु प्रायेण सत्कारेण एवं क्रियते इति कृत्वा आचार्यः आगत्य यः उक्तवान् तस्य पुत्रं पाठयति, एवमेव अस्ति। पुनः एतच्चतुष्टयानुगतप्रवर्तनात्वेन वाच्यता। लिङ्गः अर्थात् लिङ्गादेशस्य तिङः वाच्यः कः? तत्र एतश्चतुष्टयेषु प्रवर्तना अस्ति, अनुगता प्रवर्तना अस्ति, अनुस्यूता प्रवर्तना। चतुष्टयेषु केषु? विधौ, निमन्त्रणे, आमन्त्रणे, अधीष्टे च अनुस्यूता प्रवर्तना अस्ति। प्रवर्तना नाम कर्मणि प्रेरणा, कर्म कर्तुं प्रेरणा। एवञ्च वाक्यं श्रुत्वा यः शृणोति, यं प्रति उच्यते सः प्रवर्तते, तं प्रवर्तयति एतत् वाक्यम्। एवञ्च लिङ्श्रवणं प्रवर्तयति। एवञ्च वाच्यः कः? वाच्यः प्रवर्तना एव। कुत्र कुत्र अस्ति? विधौ अस्ति, निमन्त्रणे अस्ति, आमन्त्रणे अस्ति, अधीष्टेपि अस्ति प्रवर्तना। एवञ्च प्रवर्तनात्वेन वाच्यता अस्ति। प्रवर्तना वाच्या लिङ्गः, लिङ्गादेशतिङः इत्यर्थः। लिङ्गादेशतिङः प्रवर्तना वाच्या। एवञ्च पृथक् विशेषरूपेण विधि इत्यादि न चिन्तनीयं। सर्वत्रापि अनुस्यूतत्वेन प्रेरणा अस्ति इति कृत्वा, प्रवर्तना अस्ति इति कृत्वा लाघवेन व्यवहारः वाच्या प्रवर्तना। लिङ्गादेशस्य तिङः वाच्या प्रवर्तना। एवञ्च तदधिकृत्य उच्यते उक्तञ्च अस्ति प्रवर्तनारूपम् अनुस्यूतं चतुष्वपि तत्रैव लिङ्गि विधातव्यः किं भेदस्य विवक्षया। कारिका अस्ति प्रवर्तनारूपम् अनुस्यूतं चतुष्वपि तत्रैव लिङ्गि विधातव्यः। चतुष्वपि, चतुष्वपि पूर्वम् उक्तं चतुष्वपि विधि, निमन्त्रण, आमन्त्रण, अधीष्टेषु। विधि, निमन्त्रण, आमन्त्रण, अधीष्टेषु चतुषु अपि प्रवर्तनारूपम् अनुस्यूतमस्ति। प्रवर्तनारूपं, प्रवर्तनत्वम् अनुस्यूतम् अस्ति, अनुगतमस्ति, सम्बद्धमस्ति इति आशयः। तत्रैव लिङ्गि विधातव्यः। तत्रैव नाम प्रवर्तनायामेव लिङ् विधातव्यः। एवं तर्हि सूत्रं विधिमन्त्रणामन्त्रणाधीष्टसम्प्रश्नप्रार्थनेषु इति कथनापेक्षया प्रवर्तनायां लिङ् अथवा प्रेरणायां लिङ् इति वक्तव्यम्। एवञ्च तादृशकथने लाघवमस्ति। एवञ्च किं भेदस्य विवक्षया, भेदस्य विवक्षया किं प्रयोजनम्? एवञ्च भेदं कृत्वा विधिः इत्यादिरीत्या, विधिः निमन्त्रणम् इत्यादिरीत्या भेदं कृत्वा विवक्षया किं प्रयोजनम्? एवं प्रतिपादनस्य आवश्यकता का अस्ति इति आशयः। पुनः पाणिनिना एवं कृतं। वयं वदामः
तत्र लाघवात् प्रवर्तनायामेव लिङ् विधातव्यः इति। किं तद् एवञ्च न्यायव्युत्पादनार्थं वा प्रपञ्चार्थमथापि वा मिथ्यादीनाम् उपादानं चतुर्णाम् आदितः कृतः। न्यायव्युत्पादनार्थं वा इदानीं लोकव्यवहारानुसारेण तत्र एते अर्थाः ज्ञायन्ते इति कृत्वा तादृशलोकगत्यनुसारेण अर्थप्रतिपादनार्थम् एवम् आदितः मिथ्यादीनाम् उपादानं सूत्रकारेण कृतः स्यात्। एवमेव कृतः। न्यायसिद्धस्य व्युत्पादनार्थं प्रतिपादनार्थं लोकव्यवहारेण सिद्धस्य प्रतिपादनार्थम् इति यावत्। अथवा सर्वत्रापि संक्षेपं वाञ्छति आचार्यः। अर्थमात्रा लाघवेन पुत्रोत्सवं मन्यन्ते वैयाकरणाः इति वयं वदामः। एवं पाणिनिः अत्यन्तम् अल्पमेव शब्दं प्रयोक्तुं वाञ्छति। मात्रालाभः पुत्रलाभः इति व्यवहारः तादृशरीत्या एव वैयाकरणाः कार्याणि कुर्वन्ति। एवं तर्हि किमर्थं न्यायव्युत्पादनार्थम् एतादृशं करोति? तत्र अस्माभिः एवं वक्तुं शक्यते न्यायव्युत्पादनार्थम् अथवा प्रपञ्चार्थमिति। प्रपञ्चार्थम् इत्युक्ते एवं विविधरीत्या अस्ति तदेव वर्णयितुम् इति अत्यन्तम् अस्माकम् अत्यन्तं मृदुभाषामेव अस्ति तद्विषये प्रपञ्चार्थमिति। यत्र एकेन पदेन प्राप्यः अर्थः अस्ति तस्य विविधान् अंशान् अधिकृत्य कथनं न अपेक्षितमस्ति। तथापि तेषाम् अंशानामपि विशदतया प्रतिपादनमस्ति तर्हि वयं वदामः तत् कथनं प्रपञ्चार्थम् आवश्यकता नास्ति, परन्तु प्रपञ्चार्थं स्पष्टः अर्थः भवतु इति कृत्वा प्रतिपादनम् इति आशयः। न्यायव्युत्पादनार्थं वा प्रपञ्चार्थम् अथापि वा मिथ्यादीनाम् उपादानं चतुर्णाम् आदितः कृतः। मिथ्यादीनां चतुर्णाम् आदितः उपादानं तदर्थं कृतः। आदितः उपादानं कृतम्। उपादानं कृतं किमर्थं? मिथ्यादीनाम् उपादानं चतुर्णां भवति। आदितः उपादानं कृतम् एतदर्थं प्रपञ्चार्थम् इत्याशयः। अनन्तरं चिन्त्यते तत्र भूषणसारकारः वदति प्रवर्तकत्वञ्च प्रवृत्तिजनकज्ञानविषेदावच्छेदकत्वं तच्च इष्टसाधनज्ञानस्य अस्ति इति तदेव विध्यर्थः। प्रवर्तकत्वं नाम किं? प्रवृत्तिजनकज्ञानविषेदावच्छेदकत्वं। प्रवृत्तिजनकज्ञानमस्ति। इदानीं लिङ् प्रयुज्ये तर्हि तत्र इदं मां प्रवर्तयति, मम प्रवृत्तिजनकमेव एतस्य प्रवृत्तिजनक एव एतस्य अर्थः इति प्रवृत्तिजनकज्ञानं तस्य विषयः, लिङ्गः विषयः। एवञ्च तत्र लिङ्गर्थरूपस्य प्रवर्तकत्वस्य प्रतिपादनमेवं भवति।
प्रवृत्तिजनकज्ञानविषयतावच्छेदकत्वम् इति। एवञ्च प्रवृत्तिविषयकज्ञानं किमस्ति? तच्च इष्टसाधनताज्ञानस्य अस्ति इति तदेव इत्यर्थः। इष्टसाधनताज्ञानम् एव प्रवृत्तिजनकज्ञानं। यः लिङ् अर्थं शृणोति, यमुद्दिश्य लिङ् प्रयुज्यते, तस्य मनसि एवं ज्ञानं भवति, इदं कर्म मदिष्ट साधनम्, इदं कर्म मदिष्टसाधनं। यजेत इति लिङ् प्रयुज्यते, तत्र लिङ् यजधातुसम्बन्धेन भवति, यजधातोः परः भवति। तत्र यजधातोः अर्थः यागः अस्ति। एवञ्च तादृशयागस्य करणं मदिष्टसाधनं, मम इष्टसाधनम् इति ज्ञानं भवति। अतः सः यज्ञकर्मणि प्रवृत्तः भवति, सः यज्ञकर्मणि प्रवर्तते। किं कारणं? यजेत इति लिङ् श्रुत्वा सः जानाति, तत्र धातोः अर्थः फलं यागः, यागः मदिष्टसाधनः, यजेत स्वर्गकामः। अतः सः यागकर्म कर्तुम् आरभते। एवञ्च इष्टसाधनताज्ञानं प्रवर्तकं भवति। पुनः तत्र विचारः भवति, कृतिसाध्यत्वम् एव तत्र प्रवर्तनात्वं। केचित् एवं वाञ्छन्ति, यद्यप्येतत् कृतिसाध्यत्वस्याप्यस्ति तज्ज्ञानस्यापि प्रवर्तकत्वात्। अर्थात् कृतिः प्रयत्नः, मम प्रयत्नेन साध्यम् एतत्, धात्वर्थ फलं मम कृत्या साध्यं, मम यत्नेन साध्यम् इति ज्ञानमस्ति। तर्हि तत्र कर्मणि प्रवर्तते कश्चित्। एवञ्च तस्य अपि तादृशज्ञानस्यापि प्रवर्तकत्वमस्ति। एवं कृतिसाध्यत्वं प्रवर्तनात्वम् इति कस्मादुच्यते? इष्टसाधनताज्ञानम् एव प्रवर्तन इति कस्मादुच्यते इत्यत्र विचारः। किं? यदि प्रवर्तकत्वमस्ति तथापि कृतिसाध्यत्वज्ञानस्य प्रवर्तकत्वमस्ति, तथापि यागादौ सर्वत्र तल्लोकत एव लिप्यते। तादृशज्ञानं कृतिसाध्यत्वज्ञानं लोकत एव लिप्यते यागादौ। इति लोकव्यवहारात् प्राप्यते इति अन्यलभ्यत्वात् न तच्छक्यम्। एवञ्च कृतिसाध्यत्वज्ञानम् अन्यलभ्यं, लोकव्यवहारलभ्यं, न तु लिङ् श्रवणलभ्यं। लिङ् प्रयोगे एवम् अस्ति न, अनन्यलभ्यः शब्दार्थः। अन्यप्रमाणेन अन्यथा अलभ्यः यः अर्थः अस्ति, केवलं शब्दप्रयोगेण
लभ्यः अर्थः एव शब्दार्थः। अतः तदेव तादृशं यदस्ति, तादृशं यत् ज्ञायते तदेव शक्यं भवति। एवञ्च लिङ् शक्यं किमस्ति, प्रवर्तनात्वं, तच्च प्रवर्तनात्वं कृतिसाध्यत्वं न, परन्तु इष्टसाधनता ज्ञानम् एव इति आशयः। बलवदनिष्ट अननुबन्धित्वज्ञानञ्च न हेतुः द्वेषाभावेन अन्यसिद्धत्वात्। बलवदनिष्ट अननुबन्धित्वज्ञानम् अपि न हेतुः। इदानीम् एकस्मिन् कर्मणि कस्मात् प्रवर्तते, तत्र प्रवर्तकं किमस्ति इति प्रश्नः अस्ति। तर्हि एतत् कर्म मया क्रियते तर्हि तत्र बलवदनिष्टं न सम्भवति इति विचारः। बलवदनिष्ट अनुबन्धित्वम् अर्हि तर्हि अर्थात् कर्मणः फलरूपेण बलवदनिष्टं भविष्यति तर्हि कर्मणः परिणामरूपेण बलवदनिष्टं भवति तर्हि तत् ज्ञात्वा कश्चित् तत् कर्म कर्तुं न यतते। बलवदनिष्ट अनुबन्धिज्ञानम् अस्ति तर्हि एवं न करोति। बलवदनिष्ट अननुबन्धित्वज्ञानं, बलवदनिष्टस्य अननुबन्धित्वम् अस्ति अत्र, अर्थात् अनिष्टं न सम्भविष्यति इति ज्ञानमस्ति तर्हि कर्मणि कदाचित् प्रवर्तेत इति कश्चन पूर्वपक्षः। तत्र उच्यते कस्मिंश्चित् कर्मणि कश्चित् प्रवर्तते द्वेषाभावेन। तत्र मम द्वेषः अस्ति तर्हि अहं तादृशकर्म न कुर्याम्। एवम् एकैकः एवमेव तत्र बलवदनिष्टं नास्ति परिणामरूपेण इति ज्ञानमेव न, तत्र द्वेषः नास्ति किञ्चित् प्रति, तर्हि तत्र तादृशकर्म कुर्यात्। एवञ्च द्वेषाभावेन अन्यथा सिद्धम् एव प्रवर्तनम्। तत्रापि आस्तिककामुकस्य नरकसाधनताज्ञानदशायामपि उत्कृष्टेच्छायाः द्वेषाभावदशायां प्रवृत्तेः व्यभिचाराच्च। अपरम् उच्यते प्रमाणं तत्र नास्तिकः कश्चिदर्थस्य नास्तिकस्य नरकचिन्ता नास्ति, आस्तिकस्य नरकचिन्ता अस्ति। परदाराः न गन्तव्याः, कश्चित् परस्त्रियं न गच्छेत् इति नियोगः अस्ति। एवञ्च तत्र परस्त्रीगमनस्य निषेधः विधीयते। एवं तत्र यः आस्तिकः अस्ति, आस्तिकस्य अत्र विश्वासः अस्ति, परलोकः अस्ति इति विश्वासः अस्ति। एवञ्च परलोकः स्वर्गः भवेत् अथवा नरकं भवेत्। एवञ्च परस्त्रीगमनं नरकसाधकम् इति आस्तिकः जानात्येव, परन्तु सः कामुकः अस्ति तर्हि तस्य नरकसाधनता ज्ञानमस्ति परस्त्रीगमनस्य, एवमपि तस्य उत्कटेच्छा कदाचित् स्यात्।
अत्र तस्य द्वेषः नास्ति तादृशकर्म प्रति। तादृशकर्म परस्त्रीगमनं कर्म त्वेन न दुष्यते, तस्य दुष्टं नास्ति। एतादृशदशायां कदाचित् तादृशः तत्र प्रवर्तते। अतः बलवदनिष्ठ अननुबन्धित्वज्ञानमेव हेतुः इति न वक्तव्यम्। अत्र परस्त्रीगमनादिरूप कर्मणि प्रवृत्तिनिरोधः एव लिङ्लकारेण विधीयते। तर्हि तत्र द्वेषाभावदशायां तस्य प्रवृत्तिः दृश्यते कदाचित्। अतः बलवदनिष्ठ अननुबन्धित्वज्ञानं हेतुः इति न वक्तुं शक्यते। द्वेषाभावेन अपि कदाचित् प्रवृत्तेः इति आशयः। अतः प्रवर्तना का इष्टसाधनत्वमेव प्रवर्तना। उक्तञ्च मण्डनमिश्रेण आचार्येण एवम् उक्तमस्ति विधिविवेके। विधिविवेकः नाम ग्रन्थः। तस्मिन् मण्डनमिश्रैः उक्तं पुंसां नेष्टाभ्युपायत्वात् क्रियासु अन्यः प्रवर्तकः प्रवृत्तिहेतुं धर्मञ्च प्रवदन्ति प्रवर्तनाम्। तत्र आशयः पुंसां पुरुषाणां मनुष्याणां क्रियासु प्रवर्तकः अन्यः अभ्युपायत्वात् एवं प्रवर्तकः अन्या नेष्टा अन्या एवञ्च क्रियासु एवं पुंसाम् अभ्युपायत्वात् इष्टाभ्युपायत्वात् अन्यः प्रवर्तकः। पुंसाम् इष्टाभ्युपायत्वात् इष्टस्य अभ्युपायः इष्टाभ्युपायः एवञ्च इष्टसाधनम् इष्टसाधनात् अन्यः उपायः प्रवर्तकः न अस्ति। एवञ्च इष्टसाधनता ज्ञानमेव तत्र प्रवर्तकं भवति इत्याशयः। इष्टाभ्युपायत्वात् अन्यः प्रवर्तकः पुंसां क्रियासु न प्रवृत्तिहेतुं धर्मञ्च प्रवदन्ति प्रवर्तनाम्। प्रवर्तनां प्रवृत्तिहेतुं धर्मं प्रवदन्ति च अत्र हेतौ भवति। पूर्वोक्तस्य कारणम् एवं भवति। आचार्याः प्रवृत्तिहेतुं धर्मं प्रवर्तनां प्रवदन्ति। कर्मणि प्रवृत्तेः हेतुभूतः धर्मः प्रवर्तना इति आचार्याः वदन्ति। प्रवर्तनात्र इष्टसाधनता ज्ञानम् एव। प्रपञ्चितं चैतत् वैयाकरणभूषणसारे। प्रपञ्चितं चैतत् वैयाकरणभूषणे एतत् स्पष्टतया तत्र उक्तमस्ति इति आशयः।